अथ 100तमः सर्गः। जटिलम् चीरवसनम् प्राञ्जलिम् पतितम् भुवि ददर्श रामो दुर्दर्शम् युगान्ते भास्करम् यथा कथञ्चिदभिविज्ञाय विवर्णवदनम् कृशम् भ्रातरम् भरतम् रामः परिजग्राह पाणिना आघ्राय रामस्तम् मूर्ध्नि परिष्वज्य च राघवम् अङ्के भरतमारोप्य पर्यपृच्छत सादरम् क्वनु ते भूत्पिता तात यदरण्यम् त्वमागतः न हि त्वम् जीवतस्तस्य वनमागन्तुमर्हसि चिरस्य बत पश्यामि दूरात् भरतमागतम् दुष्प्रतीकमरण्येऽस्मिन् किम् तात वनमागतः कच्चिन्नु धरते तात राजाय त्वमिहागतः कच्चिन्नदीनः सहसा राजा लोकान्तरम् गतः कच्चित् सौम्यनते राज्यम् भ्रष्टम् बालस्य शाश्वतम् कच्चिच्छुश्रूषसे तात पितुः सत्यपराक्रमा कच्चिद्दशरथो राजा कुशली सत्यसङ्गरः राजसूयाश्वमेधानामाहर्ता धर्मनिश्चितः स कच्चिद्ब्राह्मणो विद्वान् धर्मनित्यो महाद्युतिः इक्ष्वाकूणामुपाध्यायो यथावत्तात पूज्यते तात कच्चिच्च कौसल्या सुमित्रा च प्रजावती सुखिनी कच्चिदार्या च देवी नन्दति कैकयी कच्चिद्विनयसम्पन्नः कुलपुत्रो बहुश्रुतः अनसूयुरनुद्रष्टा सत्कृतस्ते पुरोहितः कच्चिदग्निषु ते युक्तो विधिज्ञो मतिमान् ऋजुः कुतम् च होष्यमाणम् च काले वेदयते सदा कच्चिद्देवान् पितॄन् भृत्यान् गुरून् पितृसमानपि वृद्धांश्च तात वैद्यांश्च ब्राह्मणांश्चाभिमन्यसे विश्वस्त्रवरसम्पन्नमर्थशास्त्रविशारदम् सुधन्वानमुपाध्यायम् कच्चित्त्वम् तात मन्यसे कच्चिदात्मसमाः शूराः श्रुतवन्तो जितेन्द्रियाः कुलीनाश्चेङ्गितज्ञाश्च कृतास्ते तात मन्त्रिणः मन्त्रो विजयमूलम् हि राज्ञाम् भवति राघव सुसंवृतो मन्त्रिधुरैरमात्यैः शास्त्रकोविदैः कच्चिन्निद्रावशम् नैष कच्चित्कालेव बुध्यसे कच्चिच्चापररात्रेषु चिन्तयस्यर्थनैपुणम् कच्चिन्मन्त्रयसे नैकः कच्चिन्न बहुभिः सह कच्चित्ते मन्त्रितो मन्त्रो राष्ट्रम् न परिधावति कच्चिदर्थम् विनिश्चित्य लघुमूलम् महोदयम् क्षिप्रमारभसे कर्म न दीर्घयसि राघव कच्चिन्नु सुकृतान्येव कृतरूपाणि वा पुनः विदुस्ते सर्वकार्याणि न कर्तव्यानि पार्थिवाः कच्चिन्न तर्कैर्युक्त्या वा ये चाप्यपरिकीर्तिताः त्वया वा तव वामात्यैर्बुध्यते तात मन्त्रितम् कच्चित्सहस्रैर्मूर्खाणामेकमिच्छसि पण्डितम् पण्डितो ह्यर्थकृच्छ्रेषु कुर्यान्निःश्रेयसम् महत् सहस्राण्यपि मूर्खाणाम् यद्युपास्ते महीपतिः अथवाप्ययुतान्येव नास्ति तेषु सहायता एकोऽप्यमात्यो मेधावी शूरो दक्षो विचक्षणः राजानम् राजपुत्रम् वा प्रापयेन्महतीम् श्रियम् कच्चिन्मुख्या महत्स्वेव मध्यमेषु च मध्यमाः जघन्याश्च जघन्येषु भृत्यास्ते तात योजिताः अमात्यानुपधातीतान् पितृपैतामहान् शुचीन् श्रेष्ठाच्छ्रेष्ठेषु कच्चित्त्वम् नियोजयसि कर्मसु कच्चिन्नोग्रेण दण्डेन भृशमुद्वेजिताः प्रजाः राष्ट्रे तवावजानन्ति मन्त्रिणः कैकयीसुता कच्चित्त्वाम् नावजानन्ति याजकाः पतितम् यथा उग्रप्रतिग्रहीतारम् कामयानमिव स्त्रियः उपायकुशलम् वैद्यम् भृत्य सन्दूषणे रतम् शूरमैश्वर्यकामम् च यो हन्ति न सहन्यते कच्चिद्धृष्टश्च शूरश्च धृतिमान्मतिमान् शुचिः कुलीनश्चानुरक्तश्च दक्षः सेनापतिः कृतः बलवन्तश्च कच्चित्ते मुख्या युद्धविशारदाः
दृष्टापदाना विक्रान्तास्त्वया सत्कृत्यमानिताः कच्चिद्बलस्य भक्तम् च वेतनम् च यथोचितम् सम्प्राप्तकालम् दातव्यम् ददासि न विलम्बसे कालातिक्रमणे ह्येव भक्तवेतनयोर्भृताः भर्तुरप्यतिकुप्यन्ति सोऽनर्थः सुमहान् कृतः कच्चित् सर्वेऽनुरक्तास्त्वाम् कुलपुत्राः प्रधानतः कच्चित् प्राणांस्तवार्थेषु सन्त्यजन्ति समाहिताः कच्चिज्जानपदो विद्वान् दक्षिणः प्रतिभानवान् यथोक्तवादी दूतस्ते कृतो भरतपण्डितः कच्चिदष्टादशान्येषु स्वपक्षे दशपञ्च च त्रिभिस्त्रिभिरविज्ञातैर्वेत्सि तीर्थानि चारकैः कच्चिद्यपास्तानहितान् प्रतियातांश्च सर्वदा दुर्बलाननवज्ञाय वर्तसे रिपुसूदना कच्चिन्न लोकायतिकान् ब्राह्मणांस्तातसेवसे अनर्थकुशला ह्येते बालाः पण्डितमानिनः धर्मशास्त्रेषु मुख्येषु विद्यमानेषु दुर्बुधाः बुद्धिमान् वीक्षिकीम् प्राप्य निरर्थम् प्रवदन्ति ते वीरैरध्युषिताम् पूर्वमस्माकम् तातपूर्वकैः सत्यनामाम् दृढद्वाराम् हस्त्यश्वरथसङ्कुलाम् ब्राह्मणैः क्षत्रियैर्वैश्यैः स्वकर्मनिरतैः सदा जितेन्द्रियैर्महोत्साहैर्वृतामार्यैः सहस्रशः प्रासादैर्विविधाकारैर्वृताम् वैद्यजनाकुलाम् कच्चित्समुदिताम् स्फीतामयोध्याम् परिरक्षसे कच्चिच्चैत्यशतैर्जुष्टः सुनिविष्टजनाकुलः देवस्थानैः प्रपाभिश्च तटाकैश्चोपशोभितः प्रहृष्टनरनारीकः समाजोत्सवशोभितः सुकृष्टसीमा पशुमान् हिंसाभिरभिवर्जितः अदेव मातृको रम्यश्वापदैः परिवर्जितः परित्यक्तो भयैः सर्वैः खनिभिश्चोपशोभितः विवर्जितो नरैः पापैर्मम पूर्वैः सुरक्षितः कच्चिज्जनपदस्फीतः सुखम् वसति राघव कच्चित्ते दयिताः सर्वे कृषिको रक्षजीविनः वार्तायाम् संश्रितस्तातलोकोऽयम् सुखमेधते तेषाम् गुप्तिपरिहारैः कच्चित्ते भरणम् कृतम् रक्ष्या हि राज्ञा धर्मेण सर्वे विषयवासिनः कच्चित् स्त्रियः सान्त्वयसे कच्चित्तास्ते सुरक्षिताः कच्चिन्न श्रद्दधास्यासाम् कच्चिद्गुह्यम् न भाषसे कच्चिन्नागवनम् गुप्तम् कच्चित्ते सन्ति धेनुकाः कच्चिन्न गणिकाश्वानाम् कुञ्जराणाम् च तृप्यसि कच्चिद्दर्शयसे नित्यम् मानुषाणाम् विभूषितम् उत्थायोत्थाय पूर्वाह्णे राजपुत्रमहापथे कच्चिन्न सर्वे कर्मान्ताः प्रत्यक्षास्ते विशङ्कया सर्वे वा पुनरुत्सृष्टा मध्यमेवात्र कारणम् कच्चिद्दुर्गाणि सर्वाणि धनधान्यायुधोदकैः यन्त्रैश्च प्रतिपूर्णानि तथा शिल्पिधनुर्धरैः आयस्ते विपुलः कच्चिदल्पतरो व्ययः अपात्रेषु न ते कच्चित्कोशो गच्छति राघव देवतार्थे च पित्रर्थे ब्राह्मणाभ्यागतेषु च योधेषु मित्रवर्गेषु कच्चिद्गच्छति ते व्ययः कच्चिदार्योऽपि शुद्धात्मा क्षारितश्चापकर्मणा अदृष्टः शास्त्रकुशलैर्न लोभाद्बध्यते शुचिः गृहीतश्चैव पृष्टश्च काले दृष्टः स कारणः कच्चिन्न मुच्यते चोरो धनलोभान्नरर्षभा व्यसने कच्चिदाढ्यस्य दुर्बलस्य च राघव अर्थम् विरागाः पश्यन्ति तवामात्या बहुश्रुताः यानि मिथ्याभिशस्तानाम् पतन्त्यश्रूणि राघव तानि पुत्रपशून् घ्नन्ति प्रीत्यर्थमनुशासतः कच्चिद्वृद्धांश्च बालांश्च वैद्यान् मुख्यांश्च राघव दानेन मनसा वाचा त्रिभिरेतैर्बुभूषसे कच्चिद्गुरोंश्च वृद्धांश्च तापसान् देवतातिथीन्
चैत्यांश्च सर्वान् सिद्धार्थान् ब्राह्मणांश्च नमस्यसि कच्चिदर्थेन वा धर्ममर्थम् धर्मेण वा पुनः उभौ वा प्रीतिलोभेन कामेन न विबाधसे कच्चिदर्थम् च कामम् च धर्मम् च जयताम् वर विभज्य काले कालज्ञ सर्वान् वरद सेवसे कच्चित्ते ब्राह्मणाः शर्म सर्वशास्त्रार्थकोविदाः आशंसन्ते महाप्राज्ञ पौरजानपदैः सह नास्तिक्यमनृतम् क्रोधम् प्रमादम् दीर्घसूत्रताम् अदर्शनम् ज्ञानवतामालस्यम् पञ्चवृत्तिताम् एकचिन्तनमर्थानामनर्थज्ञैश्च मन्त्रणम् निश्चितानामनारम्भम् मन्त्रस्यापरिरक्षणम् मङ्गलाद्यप्रयोगम् च प्रत्युत्थानम् च सर्वतः कच्चित्तम् वर्जयस्येतान् राजदोषांश्चतुर्दश दश पञ्च चतुर्वर्गान् सप्तवर्गम् च तत्त्वतः अष्टवर्गम् त्रिवर्गम् च विद्यास्तिस्रश्च राघव इन्द्रियाणाम् जयम् बुद्ध्वा षाड्गुण्यम् दैवमानुषम् कृत्यम् 20 वर्गम् च तथा प्रकृतिमण्डलम् यात्रादण्डविधानम् च द्वियोनिसन्धिविग्रहौ कच्चिदेतान् महाप्राज्ञ यथा वदनुमन्यसे मन्त्रिभिस्त्वम् यथोद्दिष्टम् चतुर्भिस्त्रिभिरेव वा कच्चित् समस्तैर्व्यस्तैश्च मन्त्रम् मन्त्रयसे बुधा कच्चित्ते सफला वेदाः कच्चित्ते सफलाः क्रियाः कच्चित्ते सफलादाराः कच्चित्ते सफलम् श्रुतम् कच्चिदेषैव ते बुद्धिर्यथोक्ता मम राघव आयुष्या च यशस्या च धर्मकामार्थसंहिता याम् वृत्तिम् वर्तते तातो याम् च नः प्रपितामहः ताम् वृत्तिम् वर्तसे कच्चिद्या च सत्पथगा शुभा कच्चित् स्वादुकृतम् भोज्यमेको नाश्नासि राघव कच्चिदाशंसमानेभ्यो मित्रेभ्यः सम्प्रयच्छसि राजा तु धर्मेण हि पालयित्वा महीपतिर्दण्डधरः प्रजानाम् अवाप्य कृत्स्नाम् वसुधाम् यथा वदितश्च्युतः स्वर्गमुपैति विद्वान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 100तमः सर्गः।